नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं 20 सर्गः। चतुर्दशरक्षोवधः। ततः शूर्पणखा घोरा राघवाश्रममागता। रक्षसानाक्षचक्षेतौ भ्रातरौ सह सीतया। ते रामं पर्णशालायाम् उपविष्टं महाबलं। ददृशु सीतया सार्धं वैदेह्या लक्ष्मणेन च। तान् दृष्ट्वा राघवः श्रीमान् आगतांस्तां च राक्षसीम्। अब्रवीद् भ्रातरं रामः लक्ष्मणं दीप्ततेजसं। मुहूर्तं भव सौमित्रे सीताया प्रत्यनन्तरः। इमानस्या वदिष्यामि पदवीमागतानिह। वाक्यमेतत्ततः श्रुत्वा रामस्य विदितात्मनः। ततेति लक्ष्मणो वाक्यं रामस्य प्रत्यपूजयत्। राघवोऽपि महच्चापं चामीकरविभूषितं। चकार सज्यं धर्मात्मा तानि रक्षांसि चाब्रवीन्। पुत्रौ दशरथस्यावां भ्रातरौ रामलक्ष्मणौ। प्रविष्टौ सीतया सार्धं दुश्चरं दण्डकावनं। बलमूलाशनौ दान्तौ तापसौ धर्मचारिणौ। वसन्तौ दण्डकारण्ये किमर्थमुपहिंसत। युष्मान् पापात्मकान् हन्तुं विप्रकारान् महाकवे। ऋषीणां तु नियोगेन प्राप्तोऽहं सशरायुधः। तिष्ठतैवात्र सन्तुष्टाः नोपावर्तितुमर्हत। यदि प्राणैरिहार्तो वा निवर्तध्वं निशाचराः। तस्य तद्वचनं श्रुत्वा राक्षसास्ते 14 ऊचुर्वाचं सुसंक्रुद्धाः ब्रह्मज्ञा शूलपाणयः। क्रोधमुत्पाद्यनो भर्तुः करस्य सुमहात्मनः। त्वमेव हास्यसे प्राणान् अद्यास्माभिर्हतो युधिं। काहिते शक्तिरेकस्य बहूनां रणमूर्धनि। अस्माकमग्रदस्तातुं किं पुनर्योद्धुमाहवे। ये हि बाहुप्रयुक्तैर्नः परिगैशूलपट्टिशैः। प्राणान् त्यक्ष्यसि वीर्यं च धनुश्च करपीडितम्। इत्येवमुक्त्वा संक्रुद्धाः राक्षसास्ते 14 उद्यतायुधनिस्त्रिंशाः राममेवाभिदुद्रुवुः। अपिपत्य ततो वेगाद् पृष्ठतस्ते निशाचराः। परिकान् पट्टिशान् शूलान् निस्त्रिंशान् हेमपूषितान्। शिक्षिपुस्तानि शूलानि राघवं प्रति दुर्जयं। तानि शूलानि काकुस्तः समस्तानि 14। तावद्भिरेव चिच्छेद शरैकाञ्चनभूषणैः। ततः पश्चान् महातेजाः नाराचान् सूर्यसन्निभान्। जग्राह परमक्रुद्धः 14 शिलाशितान्। गृहीत्वा धनुरायम्य लक्ष्यानुद्दिश्य राक्षसान्। मुमोच राघवो बाणान् वज्रानिव शतक्रतुः। रुक्मपुङ्काश्च विशिखाः दीप्ता हेमविभूषिताः। ते विद्वा रक्षसां वेगाद् वक्षांसि रुधिराप्लुताः। विनिष्पेतुस्तदा भूमौ वल्मीकादिवपन्नगाः। ते भिन्नहृदया भूमौ छिन्नमूला इव द्रुमाः। निपेतु शोणितार्द्राङ्गाः विकृता विगदासवः। तान् दृष्ट्वा पतितान् भूमौ राक्षसी क्रोधमूर्छिता परित्रस्ता पुनस्तत्र व्यसृजद्भैरवस्वनान्।
सानदन्ती महानादं जवाचूर्पणका पुनः उपगम्य करं सातु किञ्चित् संशुष्कशोणितां पपात पुनरेवार्ता सनिर्यासेव सल्लकी भ्रातुः समीपे शोकार्ता ससर्जनिनतं मुहुः सस्वरं मुमुचे बाष्पं विषण्णवदना तदा निपातिनान् दृश्यरणे तु राक्षसान् प्रधाविता शूर्पणखा पुनस्ततः वदं च तेषां निखिलेन रक्षसां शशंस सर्वं भगिनीकरस्य सा। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे 14 रक्षोवतो नाम 20 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।